हरिः ओम् ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यभूतोतैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या तैष शिवरमा शिवम् बभूव ते तनुः शिवा शरव्या यातपतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरापापकाशिनि तयानस्तनुभाषन्तमया गिरिशन्ताभिषाकशीः यामिषुम् गिरिशन्तहस्ते विपर्षस्तवे शिवाम् गिरिप्रदाम् कुरु वाहिपुंसीः पुरुषम् जगत शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असत अद्य वोचगति भक्ता प्रथमो देव्योऽभिषक अहीकुश्च सर्वान् जम्बयत् सर्वाश्चयातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये क्षेमागुम् रुद्रा अभितो दिक्षु श्रुता सहस्रशो वैशागुम्भेण ईमहे असंव्योपसर्वति नीलग्रीवो विलोहितः हृदयम् गोपा अदृशन्नदृशन्नुदहार्यः उदैरम् विश्वा भूतानि सदृष्टो मृणयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीनुषे अथो ये अस्य सत्त्वानोऽहम् तेभ्योऽकरम् नमः प्रमुञ्चतन्वनस्तमुपयोरात्मियोर्जाम् याश्च ते हस्त इषवः पदाता भगवो वप अवदत्यतदुस्त्वगुम् सहस्राक्षशतेषु ते निशीर्घशल्या नामुगा शिवो नः सुमना तव द्विज्जम् तरुक्कपर्दिनो विशल्यो वानबागुम् उत अनेशन्नस्येष व आगुरस्य निषङ्गतिः या ते हेतिर्मीनुष्टवहस्ते बभूव ते तनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्याम् तव तन्वने परिधेधन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुतिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ शान्ति शान्तिः।